4 times onto the Ganesha. Om Bhū Mahaganeshamāvāhayāmi. Om Bhuvah Bhīmam Mahaganeshamāvāhayāmi. Om Svahā Bhīmam Mahaganeshamāvāhayāmi. Om Bhūrvuvah Svahā Bhīmam Mahaganeshamāvāhayāmi. So you don't have agarbatti. Wash the Pratima with 2 water there. పాలు పెరుగు లేకుండా దానికి మళ్ళీ పాలు పెరుగుకి అంటకుండా ఉండేటట్టు Keep the Pratima instead of the Kalasha. So place the Pratima on the right. Now we are mostly Lakshmi Narayana into the Pratima. Take some Aksaka into your right hand. नाभिभूताय भूषाय नमः परस्मै इतिदास्तुनु सत्यनारायणम् ओम हरिवल्लभायै नमः ओम अशोकायै नमः ओम अमृतायै नमः ओम दीप्तायै नमः ओम लोकशोकविनाशिन्यै नमः ओम धर्मनिलयायै नमः ओम करुणायै नमः ओम यशस्विन्यै नमः ओम वसुन्धरायै नमः ओम उदाराङ्गायै नमः ओम हरिण्यै नमः ओम हेममालिन्यै नमः ओम धनधान्यकरयै नमः ओम सिद्धये नमः ओम प्रेमसंज्ञायै नमः ओम शुभप्रदायै नमः ओम कृतवेश्वर ओम यो वैराम ब्रह्मणो वेदावृतेरावृताम्बुरीं तस्मै ब्रह्मज ब्रह्माज आयुक्तीर्थिं प्रजान्तरो भागदेनैवैनं प्रणयते ब्राह्मणारुषेयमुद्धरेण ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति